निर्विशेष ब्रह्मतसमुपास्महे शंकरं शंकराचार्यं केशवां बादरायण सुत्रभारस्य कृतो वन्दे भगवन्तो पुनः पुनः अज्ञानतिनिरान्दस्य ज्ञानाञ्जनशलाकया चक्षुर तस्मै गुरवे नमः ब्रह्मानन्दं परमसुखदं केवलां ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृश तत्त्वमस्यादिलक्षम् एकं नित्यं विमलमचलम् सर्वधिसाक्षीभूत भावातीतं त्रिगुणरहितम् सद्गुरुं तं नमामि ॐ नमो भगवते तुभ्यम् वासुदे निध नम संकर्षण प्रभुरनंदकुम में स्वामिनी वृषभाजा कृतार्थोऽहं कृतार्थोऽ कृतार्थोऽहं न शंशय